वाचा सा देवी यत्स्वरूपा यदुद्भुव तत्सर्वं श्रोतमिच्छामि त्वत्तो ब्रह्मविदां वर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्थया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम। देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिद्रां यदा विष्णुर्जगत्येकार्णवीकृते आस्तिर्यशेषभजत्कल्पान्ते भगवान् प्रभुः। तदा द्वावसरौ घोरो विख्यातो मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ। स नाभिकमले विष्णो स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसरोचोग्रौ प्रसुप्तं च जनार्दनं तुष्टावायोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिर्नेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं